सिंह कगराट् क्रोडात् स्ववक्त्राञ्चितम् पालाक्षस्फुट पञ्च रुचिरं बालार्ककोटिद्युतिम् हस्तै शूलकपालमुद्गरहलम् कौमोदिकी धूर्वहम् खड्वाङ्गाङ्कुशपाश पर्वतधरम् पीताम्बरम् पञ्चवक्त्रम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं दशभिर्बाहुभिर्युक्तम् सर्वकामादसिद्धिदम् पूर्वे तु वानरं वक्त्रम् हृदयं सूर्यसन्निभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलोद्भवम् अस्त्यैकं दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोज्वलितम् भीषणं भयनाशनम् पश्चिमे गारुडं वक्त्रं वज्रदंष्ट्रं महाबलम् सर्वरोगप्रशमनं विषरोगनिवारणम् उत्तरे सूकरं वक्त्रं कृष्णदीप्तनकोज्ज्वलं पाताले सिद्धितं नृणां ज्वररोगादिनाशनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विपेन्द्र सर्वविद्या एतत् पञ्चमुखं तस्य जायतामभयङ्करं खड्गं त्रिशूलं खड्वाङ्गं पाचमङ्कुशपर्वतौ द्वौ मुष्टिसङ्गतौ मूर्ध्नि सायुधैर्धच ुर्भुजैः एतान्यायुधजालानि धारायन्तं यजामहे प्रेतासनो विविष्टं तु सर्वाभरणभूषितम् सर्वाश्चर्यमयम् देवम् अनन्तं विश्वतोमुखम् पञ्चाशमुच्यतमनेकविचित्र वीर्यम् श्रीशङ्ख चक्रमणि सर्पभुजाग्रदेशम् पीताम्बरौ प्रचोदितं कपिवरं हृदि भावयामि मां पश्य पश्य हमान् विजदृष्टिपातैः मां रक्ष रक्ष परितो रिपुदुक्कपत् वश्यां कुरु त्रिजगतिं वसुदाधिपानाम् मे देहि देहि महतीं वसुधां श्रियं च मे देहि देहि महतीं वसुधां श्रियं च ध्यायेद्वानरनारसिंहकगराट् क्रोडात् स्ववक्त्राञ्चितं पालाक्षस्फुटपञ्चवक्त्रं रुचिरं बालार्ककोटिद्युतिम् हस्तै शूलकपालमुद्गरहलं कौमोदिकी धूर्वहम् खड्वाङ्गाङ्कुशपाशपर्वतधरम् पीताम्बरं वानरम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं दशभिर्बाहुभिर्युक्तं सर्वकामादसिद्धिदम् पूर्वे तु वानरं वक्त्रं हृदयं सूर्यसन्निभं दंष्ट्राकरालवदनम् भ्रुकुटीकुटिलोद्भवम् अस्त्यैकं दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोज्वलितं भीषणं भयनाशनम् पश्चिमे गारुडं वक्त्रं वज्रदंष्ट्रं महाबलं सर्वरोगप्रशमनम् विषरोगनिवारणम् उत्तरे सूकरं वक्त्रं कृष्णदीप्तनकोज्ज्वलम् पाताले सिद्धिदं नृणां ज्वररोगादिनाशनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विपेन्द्र सर्वविद्या विनिर्व्युह एतत्पञ्चमुखं तस्य जायतामभयंकरं। खड्गं त्रिशूलं खड्वाङ्गं पाचमङ्कुशपर्वतौ द्वौ मुष्टिसङ्गतौ मूर्ध्नि सायुधैर्धशदुर्भुजैः एतान्यायुधजालानि धारायन्तं यजामहे प्रेतासनो विविष्टं तु सर्वाभरणभूषितम् सर्वाश्चर्यमयम् देवम् अनन्तं विश्वतोमुखम् पञ्चाश्यमुच्चतमनेकविचित्र वीर्यम् श्रीशङ्ख पीताम्बरं कवचकुण्डलनू पुराङ्गौ प्रचोदितम् कपिवरं हृदि भावयामि मां पश्य पश्य हनुमान् विजयदृष्टिपातैः मां रक्ष रक्ष परितो रिपुदुक्क पञ्जात। वश्यां कुरु त्रिजगतिं वसुदाधिपानाम् मे देहि देहि महतीं वसुधां श्रियं च मे देहि देहि महतीं वसुधां श्रियं च ध्यायेद्वानरनारसिंहखगरात् क्रोडात् स्ववक्त्राञ्चितं पालाक्षस्फुट पञ्चवक्त्रं रुचिरं बालार्ककोटिद्युतिम् हस्तै शूलकपालमुद्गरहलं कौमोदिकी धूर्वहम् खड्वाङ्गाङ्कुशपाशपर्वतधरम् पीताम्बरं वानरम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं दशभिर्बाहुभिर्युक्तं सर्वकामादसिद्धिदम् पूर्वे तु वानरं वक्त्रं हृदयं सूर्यसन्निभम् दंष्ट्राकराळवदनम् भ्रुकुटीकुटिलोद्भवम् अस्त्यैकं दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोज्वलितं भीषणं भयनाशनं पश्चिमे गारुडं वक्त्रं वज्रदंष्ट्रं महाबलम् सर्वरोगप्रशमनम् विषरोगनिवारणम् उत्तरे सूकरं वक्त्रं कृष्णदीप्तनकोज्ज्वलं पाताले सिद्धितं नृणां ज्वररोगादिनाशनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विपेन्द्र सर्वविद्या एतत्पञ्चमुखं तस्य जायतामभयङ्करं खड्गं त्रिशूलं खड्वाङ्गं पाचमङ्कुशपर्वतौ द्वौ मुष्टिसङ्गतौ मूर्ध्नि सायुधैर्धच दुर्भुजैः एतान्यायुधजालानि धारायन्तं यजामहे प्रेतासनो विविष्टं तु सर्वाभरणभूषितम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् पञ्चाश्यमुच्यतमनेकविचित्र वीर्यम् श्रीशङ्ख चक्रमणि सर्पभुजाग्रदेशं। पीताम्बरं कवचकुण्डलनूपुराङ्गौ प्रचोदितम् कपिवरं हृदि भावयामि मां पश्य पश्य हनुमान् विजदृष्टिपातैः मां रक्ष रक्ष परितो रिपुदुक्क पञ्जात् वश्यां कुरु त्रिजगतिं वसुदाधिपानाम् मे देहि देहि महती वसुधा श्रिय मे देहि देहि महती वसुधाम श्रीयंचा ध्यायेद्वानरनारसिंहखगरात् क्रोडात् स्ववक्त्राञ्चितं पालाक्षस्फुटपञ्चवक्त्रं रुचिरं बालार्ककोटिद्युतिम् हस्तै शूलकपालमुद्गरहलं कौमोदिकी धूर्वहम् खड्वाङ्गाङ्कुशपाशपर्वतधरम् पीताम्बरं वानरम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं दशभिर्बाहुभिर्युक्तं सर्वकामादसिद्धिदम् पूर्वे तु वानरं वक्त्रं हृदयं सूर्यसन्निभम् ष्ट्राकरालवदनं भ्रुकुटीकुटिलोद्भवम् अस्त्यैकं दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोज्वलितं भीषणं भयनाशनम् पश्चिमे गारुडं वक्त्रं वज्रदंष्ट्रं महाबलम् सर्वरोगप्रशमनं विषरोगनिवारणम् उत्तरे सूकरं वक्त्रं कृष्णदीप्तनकोज्ज्वलं पाताले सिद्धिदं नृणां ज्वररोगादिनाशनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विपेन्द्र सर्वविद्या विनिर्वियुह एतत् पञ्चमुखं तस्य जायतामभयङ्करं खड्गं त्रिशूलं खड्वाङ्गं पाचमङ्कुशपर्वतौ द्वौ मुष्टिसङ्गतौ मूर्ध्नि सायुधैर्धचगुर्भुजैः एतान्यायुधजालानि धारायन्तम् यजामहे प्रेतासनो विविष्टम् तु सर्वाभरणभूषितम् सर्वाश्चर्यमयम् देवम् अनन्तं विश्वतोमुखम् पञ्चाशमुच्यतमनेक विचित्र श्रीशङ्खचक्रमणिसर्पभुजाग्रदेशम् पीताम्बरं कवचकुण्डलनू पुराङ्गौ प्रचोदितं कपिवरं हृदि भावयामि मां पश्य पश्य हनुमान् विजयदृष्टिपातैः मां रक्ष रक्ष परितो रिपुदुक्क पञ्जात। वश्यां कुरु त्रिजगतिं वसुदाधिपानाम् मे देहि देहि महतीं वसुधां श्रियं च मे देहि देहि महतीं वसुधां श्रियं च ्यायेद्वानरनारसिंहकगराट् क्रोडात् स्ववक्त्राञ्चितं पालाक्षस्फुटपञ्चवक्त्रं रुचिरं बालार्ककोटिद्युतिम् हस्तै शूलकपालमुद्गरहलं कौमोदिकी धूर्वहम् खड्वाङ्गाङ्कुशपाशपर्वतधरम् पीताम्बरं वानरम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं दशभिर्बाहुभिर्युक्तं सर्वकामादसिद्धिदम् पूर्वे तु वानरं वक्त्रं हृदयं सूर्यसन्निभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलोद्भवम् अस्त्यैकं दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोज्वलितं भीषणं भयनाशनम् पश्चिमे गारुडं वक्त्रं वज्रदंष्ट्रं महाबलम् सर्वरोगप्रशमनं विषरोगनिवारणम् उत्तरे सूकरं वक्त्रं कृष्णदीप्तनकोज्ज्वलम् पाताले सिद्धितं नृणां ज्वररोगादिनाशनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विपेन्द्र सर्वविद्या विनिर्व्युह एतत्पञ्चमुखं तस्य जायतामभयंकरं खड्गं त्रिशूलं खड्वाङ्गं पाचमङ्कुशपर्वतौ द्वौ मुष्टिसङ्गतौ मूर्ध्नि सायुधैर्धचपुर्भुजैः एतान्यायुधजालानि धारायन्तं यजामहे प्रेतासनो विविष्टं तु सर्वाभरणभूषितम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् पञ्चाश्यमुच्चतमनेकविचित्र वीर्यम् श्रीशङ्ख पीताम्बरं कवचकुण्डलनू पुराङ्गौ प्रचोदितं कपिवरं हृदि भावयामि मां पश्य पश्य हनुमान् विजयदृष्टिपातैः मां रक्ष रक्ष परितो रिपुदुक्क पञ्जात् वश्यां कुरु त्रिजगतिं वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च मे देहि देहि महतीं वसुधां श्रियं च